भूतानि त्रिपादशामृतन्द्रिवे सुसाधो नवनीति पुरुषो पादो विजयः भवद्गुरोः ततो विश्वं यज्ञामसाशरान्धसने अभिततो विराट जायते विराजो अधिपूर्वः सजातो अतिरिक्तपश्चातो विमतो पुरः तस्मादज्ञा सर्वभूतः समृद्धं बृहराज्यम् पशूषां चक्रे वायव्यानारण्याग्राम्या जगे तस्मादज्ञा सर्वभूतः समृद्धं बृहराज्यम् पशूषां चक्रे वायव्यानारण्याग्राम्या जगे तस्मादज्ञा सर्वभूतरिचः सामानि जग्रे छन्दावं श्रीजग्रे तस्माजु तस्मादजायतौ तस्मादस्माजायन्त जगे चोभयादतः गावो हजगे तस्माजाता जावयः तं यज्ञं हरिजुप्रोक्षन्मुरुखन्यातमृतः तेन देवा यजन्तसाध्यारिकयतजे चतुर्भं यदधो गलिदाब्जकल्पयन्नामुखं किंवशासे किं बाहो किमूरुपादा उच्येते ब्राह्मणो समुखमासेताहु राजन्यः त्रिदः उरुतनुचतुर्वैकः परिभागं शुद्धो वजायत चन्द्रमा मनसो जातचक्षोः